ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं पञ्चाशीतितमं दशकं जरासन्धवधवर्णनं शिशुपालवधवर्णनं च। ततो मगधभूभृता चिरनिरोधसङ्क्लेशितं शताष्टकयुतायुतद्वितयमीश भूमिभृताम् अनाथशरणाय ते कमपि पूरुषं प्राहिणोत् अयाचत समागधक्षपणमेव किं भूयसा। ययासुरभिमागधन्तदनु नारदोदीरितात् युधिष्ठिरमखोद्यमादुभयकार्यपर्याकुलः विरुद्धजयिनोद्धरादुभयसिद्धिरित्युद्धवे शशंसुषि निजैः समं पुरमियेथ यौधिष्ठिरीम्। अशेषदयितायुते त्वयि समागते धर्मजः विजित्य सहजैर्महीं भवदपाङ्गसंवर्धितैः श्रियन्निरुपमां वहन्नहः भक्तदासायितम् भवन्तमयि मागध्ये प्रहितवान् स भीमार्जुनम्। गिरिव्रजपुरं देवयूयन्त्रयः यया च समरोत्सवं द्विजमिषेण तं मागधम् अपूर्णसुकृतं त्वमुं पवनजेन सङ्ग्रामयन् निरीक्ष सह जिष्णुना त्वमपि राजयुद्धा स्थितः अशान्तसमरोद्धतं विटपपाटनासंज्ञया निपात्य जरसः पवनजेन निष्पाटितं विमुच्य नृपतीन् मुदा समनुगृह्य भक्तिं परां दिदेशित्थगतस्पृहानपि च धर्मगुप्त्यै भुवः प्रचक्रुषि युधिष्ठिरे तदनुराजसूयाध्वरम् प्रसन्नभृतकी भवत्सकलराजकव्याकुलम् त्वमप्ययि जगत्पते द्विजपदावनेजादिकम् चकर्थ किमु कथ्यते नृपवरस्य भाग्योन्नतिः। ततः सवनकर्मणि प्रवरमग्र्यपूजाविधिं विचार्य सह देववागनुगतः स धर्मात्मजः व्यधत्त भवते मुदा सदसि विश्वभूतात्मने तदा ससुरमानुषं भुवनमेव तृप्तिं दधौ। ततः सपदि चेदिपो मुनिनृपेषु तिष्ठत्स्वहो सभाजयति को जडः पशुपदुर्दुरूटं वटुम् इति त्वयि स दुर्वचो विततिमुद्वमन्नासनात् उदापतदुदायुधः समपतन्नमुं पाण्डवाः निवार्य निजपक्षगानभिमुखस्य विद्वेषिणः त्वमेव जहृषे शिरोदनुजदारिणा स्वारिणा जनुस्त्रितयलब्धया सततचिन्तया शुद्धधीः त्वया स परमेकतामधृतयोगिनां दुर्लभाम्। ततः सुमहिते त्वया क्रतुवरे निरूढे जनः ययौ जयति धर्मजो जयति कृष्ण इत्यालपन् खलः स तु सुयोधनो धुतमनः सपत्नश्रिया मयार्पितसभामुखे स्थलजलभ्रमादभ्रमीत् तदा हसितमुत्थितं द्रुपदनन्दना भीमयोः अपाङ्गकलया विभो किमपि तावदुजृम्भयन् धराभरनिराकृतौ सपदि नाम बीजं वपन् जनार्दनमरुत्पुरी निलय पाहि मामामयात्। इति श्रीमन्नारायणीये जरासन्धवधवर्णनं शिशुपालवधवर्णनं चेति पञ्चाशीतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।